ஸ்ரீமத் பாகவதம் 8வது ஸ்கந்தம் 24வது அத்தியாயம். அத சதுர்விம்சோऽध्यायः. ராஜோவாச்ச பகவன் ஸ்ரோதுமிச்சாமி ஹரேரத்புதகர்மணः அவதார கதாமாத்யாம் மாயாமத்ஸ்ய விடம்பனம் यदर्थम् अददात् रूपं मात्स्यं लोकजुगुप्सितं तमप्रकृतिदुर्मर्शं कर्मग्रस्त इवेश्वरः एतन्नो भगवन् सर्वं यथावद्वक्तुमर्हसि उत्तमश्लोकचरितं सर्वलोकसुखावहम् सुतोवाच इत्युक्तो विष्णुरातेन भगवान् बादरायणिः उवाच चरितं विष्णोर्मत्स्यरूपेण यत्कृतं श्रीशुकोवाच गोविप्रसुरसाधूनां चन्तसामपि चेश्वरः रक्षामिच्छंस्तनुर्दत्ते धर्मस्यार्थस्य चैव हि उच्चावशेषु भूतेषु चरन् वायुरिवेश्वरः नो चावसत्वं भजते निर्गुणत्वाद्धियो गुणैः आसीदतीतकल्पान्ते ब्राह्मो नैमितिको लयः समुद्रोपप्लुतास्तत्र लोका भूरातयो नृप कालेनागतनिद्रस्य धातुशिशयिषोर्बली मुखतो निःसृतान् वेदान् हयग्रीवो अन्तिके हरत् ज्ञात्वा तद्दानवेन्द्रस्य हयग्रीवस्य चेष्टितं दधार शबरीरूपं भगवान् हरिरीश्वरः तत्र राजऋषिकश्चिन्नाम्ना सत्यव्रतो महान् नारायणपरोत्तप्य तपस्य सलिलाशनः योऽसावस्मिन् महाकल्पे तनयस्य विवस्वतः श्रद्धदेव इति ख्यातो मनुत्वे हरिनार्पितः एकदा कृतमालायां कुर्वतो जलतर्पणं तस्याञ्जल्यदके काचिच्च पर्यकाभ्यपद्यत सत्यव्रतोऽञ्जलिलिगतां सहतो येन भारत उत्ससर्जनदीतो ये शबरीं द्रविडेश्वरः तमगसाति करुणं महाकारुणिकं नृपं यथोभ्यो ज्ञाति गादिभ्यो दीनां मां दीनवत्सल कथं विसृजसे राजन् भीतामस्मिन् सरिज्जले तमात्मनो अनुग्रहार्थं प्रीत्या मत्स्य वपुर्धरम् अजानन् रक्षणार्थाय शबर्यासमनो ददे तस्यादीनतरं वाक्यमाश्रुत्य स महीपतिः कलशाप्सु निधायैनां दयालुर्निन्य आश्रमम् सा तु तत्रैकरात्रेण वर्धमाना कमण्डलो अलब्ध्वा आत्मावकाशं वा इदमाह महीपतिं नाहं कमण्डलावस्मिन् कृच्छरं वस्तुमिगोत्सहे कल्पयोकसुविपुलं यत्राहं निवसे सुखं स येनां तत आदाय न्यधादौ दञ्जनोदके तत्र क्षिप्ता मुहूर्तेन हस्तत्रयमवर्धत न म एतदलं राजन् सुखं वस्तु मुदञ्चनं पृथुदेहि पदं मह्यं यत्त्वाहं शरणं गता तत आदाय सा राज्ञा क्षिप्त्वा राजन् सरोवरे तदावृत्यात्मना सोऽयं महामीनो अन्ववर्धत नैतन्मे स्वस्तये राजन्नुदकं सलिलौकसः निदेहि रक्षायोगेन हृदे माम विदासिनी इत्युक्तसो अनयन् मत्स्यं तत्र विदासिनी जलाशये सम्मितं तं समुद्रे प्राक्षिपज्जशं क्षिप्यमानस्तमाहेद निगमां मकरादयः
अदन्त्यति बलावीरमां नोः स्रष्टुमर्हसि एवं विमोहितस्तेन वदथा वल्गुभारतीं तमाह को भावनस्मान् मत्स्यरूपेण मोहयन् नैवं वीर्यो जलचरो दृष्टोऽस्माभिश्रुतोऽपि च यो भवान् योजनशतमह्नाभिव्यानशेषरः नूनं त्वं भगवान् साक्षात् दरिनारायणो व्ययः अनुग्रहाय भूतानां दत्से रूपं जलोकसां नमस्ते पुरुषश्रेष्ठ सिद्ध्युत्पत्त्यप्यश्वेश्वर भक्तानां न प्रपन्नानां मुख्यो ह्यात्मकतिर्विभो सर्वे लीलावतारास्ते भूतानां भूतिहेतवः ज्ञातुमिच्छामि यतो रूपं यदर्थं भवता धृतं न ते अरविन्दाक्षपातोपसर्पणं मृषा भवेत् सर्वसुहृत्प्रयात्मनः यतेतरेषां पृथगात्मनां सताम् अधिदृशो यत्त्वपुरद्भुतं हीनः श्रीशुकोवाच इति ब्रुवाणं नृपतिं जगत्पतिः सत्यव्रतं मत्स्य वपुर्युगक्षये विहर्तु कामप्रलयार्णवे अब्रवीच शिखिर्षुरे कान्तजनप्रियप्रियं श्रीभगवानुवाच सप्तमे अद्य तनुदूर्ध्वम् अहन्येतदरिन्दम निमक्षत्यभ्ययाम्बोधौ त्रैलोक्यं भूर्भुवादिकं त्रिलोक्यां लीयमाणायां संवर्ताम्बसि वै तदा उपस्थास्यति नौ काचित् विशाला त्वां मयेरिता तं तावदोषधि सर्वा बीजान् युच्छावचानि च सप्तर्षिभिः परिवृतः सर्वसत्त्वोपबृंहितः आरुह्य बृहतीं नावं विचरिष्यस्य विप्लवः एकार्णवे निरालोके ऋषीणामेव वर्चसा दोधूयमानां तां नावं समीरेण बलीयसा उपस्थितस्य मे शृङ्गे निबध्निः महाहिना अहं त्वां ऋषिभिः साकं सहनावमुदन्वती विकर्षन् विचर्ष्यामि यावद्ब्राह्मी निशा प्रभो मदीयं महिमानं च परं ब्रह्मेति शब्दितं वेत्स्यस् अनुगृहीतं मे सम्प्रश्ने विवृतं हृदि इन्तमादिश्य राजानं हरिरन्तरदीयत सोऽन्ववैक्षत तं कालं यं ऋषिकेश आदिशत् आस्तीर्यदर्भान् प्राकुलान् राजर्षि प्रागुदङ्मुखः निशसाद हरेपादौ चिन्तयन् मत्स्यरूपिणः ततः समुद्र उद्वेल सर्वतः प्लावयन्महीं वर्धमानो महामेघैर्वर्षद्भिः समदृश्यत ध्यायन् भगवता देशं ददृशेनावमागतां तामारुरोह विभ्रेन्द्रे आधायौषधिविरुधः तमुचुर्मुनय प्रीता राजन् ध्यायस्य केशवं स वै न सङ्कटा तस्माद् अविदाशं विदास्यति सोऽनुध्यातस्ततो राज्ञा प्रादुरासीन् महार्णवे एकशृङ्गधरो मत्स्यो हैमोनियुतयोजनः निबध्य नावं तशृङ्गे यथोक्तो हरिणा पुरा वरत्रेणाहिना तुष्टस् तुष्टावमधुसूदनम् राजोवाच अनाद्याविद्योपहतात्मसंविद स्तन्मूलसंसारपरिश्रमातुराः यदृच्छयेहोपसृता यमाप्नुयोर्विमुक्तितो न परमो गुरुर्भवान् जनो बुधोऽयं निजकर्मबन्धनः सुखेच्छया कर्म समीहते सुखं यत्सेवया तां विधुनोत्यसन्मतिं ग्रन्थिं च बिन्द्याद् धृतयं स नो गुरुः
यत्सेवयाग्नेरिव रुद्ररोदनं पुमान् विजह्यान्मलमात्मस्नस्तमः भजेत वर्णं निजमेष सोऽव्ययो भूयात् स एष परमो गुरुर्गुरुः न यत्प्रसादायुतभागलेश मन्ये च देवा गुरवो जना स्वयं कर्तुं समेता प्रभवन्ति पुंसः तमीश्वरं त्वां शरणं प्रपद्ये अचक्षुरन्धस्य यथाग्रणीकृतस् तथा जनस्य विदुषो बुधो गुरुः त्वमर्कदृक् सर्वदृशां समीक्षणो वृथो गुरुर्न स्वगतिं बुभुत्सतां जनो जनस्यादिशते शतिं मतिं यया प्रपद्येत दुरत्ययं तमः त्वं त्वययं ज्ञानम् अमोघमञ्जसा प्रपद्येते येन जनो निजं पदं त्वं सर्वलोकस्य सुकृत्प्रियेश्वरो ह्यात्मा गुरुज्ञानम् अभीष्टसिद्धिः तथापि लोको न भवन्तमन्दतिर्जानाति सन्तं हृदि बद्धकामः तं त्वामहं देववरं वरेण्यं प्रपद्य ईशं प्रतिबोधनाय चिन्त्यर्थदीपैर्भगवन् वचोभिर्ग्रन्थीन् हृदयान् विवृणु स्वमोक्तः श्रीशुकोवाच इत्युक्तवन्तं नृपतिं भगवानादिपूरुषः मत्स्यरूपी महाबोधौ विहरंस्तत्त्वम् अब्रवीत् पुराणसंहितां दिव्यां साङ्ख्ययोगक्रियावतीं सत्यव्रतस्य राजर्षेरात्मगुह्यमशेषतः आश्रोषिदृषिभिः साकम् आत्मतत्त्वमसंशयम् नाव्यासीनो भगवता प्रोक्तं ब्रह्म सनातनम् अतीतप्रलयापाय उत्थिताय स वेदसे हत्वासुरं हयग्रीवं वेदान् प्रत्याहरद्दितरिः स तु सत्यव्रतो राजा ज्ञानविज्ञानसंयुतः विष्णोप्रसादात् कल्पेऽस्मिन् नासीद्वैवस्वतो मनुः सत्यव्रतस्य राजर्षेर्मायामत्स्यस्य शार्ङ्गिणः संवादं महदाख्यानं श्रुत्वामुच्यते किल्बिषात् अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् प्रलयपयसि दातुं सुप्तशक्तेर्मुखेभ्यः श्रुतिगणम् अपनीतं प्रत्युपादत्तः त्वा दिदिजमगदयद्यो ब्रह्मसत्यव्रतानां तमहम् अखिलहेतुं जिह्ममीनं नतोऽस्मि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे मत्स्यावतारचरितानुवर्णनं नाम चतुर्विंशोऽध्यायः समाप्तोऽयम् अष्टमस्कन्धः ॐ तत्सत् श्रीहर्ये नमः श्रीहर्ये नमः श्रीहर्ये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द सद्गुरुनाथ महाराज की जय।